सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। देवः किं दृष्टः? कश्चन आश्रमः। तत्र आसन् बहवः शिष्याः। कदाचित् प्रवचनसमये गुरुः अवदत्, देवः यद्यपि निराकारः तथापि तस्य भावस्य अनुगुणं सः आत्मानं दर्शयति इति। अनन्तरदिने आनन्दः नाम शिष्यः गुरुम् अवदत्, गुरुवर्य, भवतः कथनं सत्यं। ह्यः मया देवं ध्यायता शयनं कृतम् आसीत्। अत्रान्तरे उज्ज्वलः प्रकाशः दृष्टः। सः आसीत् देवः। मया तेन सह दीर्घकालं यावत् सम्भाषणं कृतम् इति। एतस्य श्रवणात् अन्ये सर्वे उच्चैः अहसन्। गुरुः तु साधु साधु, तस्य भावस्य श्रद्धायाः च अनुगुणं सर्वं प्रवर्तते इत्यतः अत्र हसनीयं किमपि नास्ति इति अवदत्। अनन्तरकाले अपि आनन्दः तदा तदा वदति स्म, मया देवः दृष्टः, तेन सह मया सम्भाषणं कृतम् इति। एतत् श्रुत्वा अन्ये शिष्याः तस्य उपहासम् अकुर्वन्। एवं बहुवारं प्रवृत्तम्। अथ कदाचित् गुरुः अवदत्, भोः आनन्द, देवः दृष्टः इति तव कथनम् अन्येषाम् उपहासः च बहुधा प्रवृत्तम्। वस्तुतः त्वं देवं दृष्टवान् इत्यत्र न प्रमाणम्। अतः एतदवसरे त्वया एकं कार्यं करणीयम्। पुनः देवः यदा दृश्येत तदा त्वया सह प्रष्टव्यः यत् गुरुत्वप्राप्तितः पूर्वं मया किं किं पापकार्यं कृतम् इति। मया तदवसरे यानि पापकार्याणि कृतानि तानि मया ज्ञायन्ते, देवेन च ज्ञायन्ते, न तृतीयेन। तानि ज्ञात्वा त्वं वद, तदा त्वया देवः दृष्टः इत्येतत् प्रमाणितं भवेत् इति। अनन्तरदिने आनन्दः अवदत्, गुरुवर्य, भवत्कथनानुगुणं मया देवः पृष्टः, किन्तु मया समुचितम् उत्तरं न प्राप्तम् इति। तदा अन्ये सर्वे उपहसन्तः अवदन्, देवः दृष्टः चेदेव खलु समुचितम् उत्तरं प्राप्येत। अनेन देवः न दृष्टः एव, अतः समुचितम् उत्तरमपि न प्राप्तम् इति। गुरुः आनन्दम् अपृच्छत्, किमर्थं त्वया समुचितम् उत्तरं न प्राप्तं? देवेन किम् उक्तम् इति। तदा आनन्दः अवदत्, भवद्गुरुणा कृतानां पापकार्याणां विवरणं नाहं स्मरामि। तेन यानि पापकार्याणि कृतानि स्युः तानि मया क्षान्तानि, विस्मृतानि च। अतः तानि इदानीं मया न स्मर्यन्ते इति देवः अवदत्। एतत् श्रुत्वा पीठात् उत्थाय आगत्य गुरुः आनन्दम् आलिङ्ग्य अवदत्, त्वया देवः दृष्टः इत्यत्र सन्देहः एव नास्ति। यः दोषान् क्षाम्यन् औदार्य दर्शयेत् सः एव देवः। यः दोषान् दृष्ट्वा दण्डनं चिन्तयेत् सः तु मानवः। अतः त्वया देवः दृष्टः इत्यत्र सन्देहः एव नास्ति इति।